गुरुरेव गतिः गुरुमेव भजे गुरुनैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो ब्रवीमि संस्कृतं वाचा ध्यायामि संस्कृतं हृदा कुर्वे सेवां च कायेन वन्दे संस्कृतमातरम् यो नरः संस्कृतव्योम्नि आलयं रमते मुदा संस्कृतिं चैव संस्कारं विन्दते नात्र संशयः। असाध्य साधक स्वामिन् असाध्यं तव किं वद रामदूत दया सिन्धो मत्कार्यं साधय प्रभो येनाक्षर समाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। भारत मातरं प्रणम्य दैवीं सारस्वत सरस्वतीं च नत्वा अस्मद् व्याकरण परंपरागत गुरून् च साञ्जलिबद्धं प्रणम्य अत्र आगतेभ्यः सर्वेभ्यः व्याकरण जिज्ञासुभ्यः नमस्सुमाञ्जलिं व्याहरामि। व्योम संस्थापरतया सर्वेभ्यः लघु सिद्धांत कौमुदी छात्रेभ्यः स्वागतं व्याहरामि। अद्य सुदिनं वर्तते। अद्य प्रातः षष्ठी पूजा संपन्ना अस्माकं गृहे। तत्र सुब्रह्मण्यस्य विषये आगच्छति व्याकरण नवोत्कृष्टाय नमः इति। एवं आञ्जनेयस्य विषये अपि वयं यदा चिन्तयामः नवव्याकरण पंडितः आञ्जनेयः इति अस्माभिः पुराणेषु ज्ञायते। किमर्थम् अद्य सुदिनम् इत्युक्ते तादृश देवेभ्यः अपि अधीयते इदं व्याकरणशास्त्रं। पदशास्त्रम्, अस्य शब्दानुशासनम् इत्यादि अपर नामानि वर्तन्ते। लघु सिद्धांत कौमुदी छात्रेभ्यः सर्वेभ्यः अद्य कश्चन महान् अवसरः प्राप्तः। कः सः अवसरः इत्युक्ते व्याकरणशास्त्र प्रवेशः, पाणिनीय प्रवेशः अद्य गुरु द्वारा अस्माभिः प्राप्यते। अहम् इदानीमपि स्मरामि 2006 तमे वर्षे यदा अहं प्रथमवारं तत्र विदुष्या विजयलक्ष्मी महोदयया अहं पाणिनीय प्रवेशः कारितः तया कारिता। प्रथमदिने माहेश्वर सूत्रस्थ प्रत्याहार विषयं ज्ञात्वा एव अहम् आनन्दप्लावितो अभवम्। अहं चिन्तितवान् कीदृशम् एतत् शास्त्रम् अवश्यं सम्यग्रीत्या पठनीयम् इति। गुरुकृपया अध्ययनं च लब्धम्। एवमेव अस्माकं अत्र मध्ये सौम्या भगिनी सा परंपरागत व्याकरण शास्त्र शिक्षणं प्राप्य स्वयं तत्र विद्यावारिधि पदवीं प्राप्य सा पाठने व्याकरण शास्त्र पाठने अपि नैपुण्यं प्राप्य सा अस्मान् लघु सिद्धांत कौमुदीम् अहं पाठयामि, सम्यग्रीत्या पाठयामि, भिन्नरीत्या पाठयामि इति धिया अद्य अस्माकं मध्ये सा राराजते। सौम्या भगिन्यै स्वागतं व्याहरामि।
हार्दं स्वागतं व्याहरामि। सौम्या भगिनी विषये रमा भगिनी अनन्तरं वक्ष्यति। व्योमसंस्थया किं क्रियते लघुसिद्धान्तकौमुदी कक्षायाम् इत्युक्ते अस्माकं ध्येयः अतीव सरलतया शास्त्रविषयाः प्रतिपादनीयाः, अभ्यासाः देयाः। तत्र भगिनी अनन्तरं वक्ष्यति। तत्र अभ्यासाः प्रायः अभ्यासकक्षाः भिन्नाः भवन्ति, अभ्यासचर्चाविषयाः भिन्नाः भवन्ति, अभ्यासाः देयाः। अध्ययनसामग्री स्टडी मेटीरियल् इति यत् उच्यते तद् अस्माभिः दीयते। तन्त्रांशद्वारा ध्वनिमुद्रणं, चित्रमुद्रणं, वीडियो, ऑडियो, यूट्यूब, कोर्स पेज इत्यादिकं सर्वं यत् अत्र लभ्यते तदपि सुलभतया लभ्यते। सुलभतया लभ्यते इति कारणेन अस्माकम् अश्रद्धा न भवेत्। एतदहं छात्रेभ्यः वक्तुम् इच्छामि। कृपया एतत् शास्त्राध्ययनम् इति चिन्तयन्तु। शास्त्राध्ययनम् इत्युक्ते किञ्चित् भिन्नं भवति। प्रथमं शास्त्राध्ययनस्य अस्माकं गुरवः वदन्ति प्रथमसोपानं श्रद्धा। तत्र शास्त्राध्ययनं सम्यक् कर्तव्यं चेत् अस्माकं ग्रन्थस्य उपरि श्रद्धा, ग्रन्थकर्तुः उपरि आदरः भवेत्। सदा तत्र अस्माकं ज्येष्ठाः वदन्ति यः अध्यापकः तेन शास्त्राध्ययनसमये पूर्वावलोकनं कृत्वा शास्त्र अध्यापनं करणीयं, छात्रेण परावलोकनं करणीयम्। इत्युक्ते पाठ अनन्तरं तस्मिन् दिने एव तस्य दिनस्य पाठस्य मननं, श्रवणं मननं, निदिध्यासनादि श्रवणं मननं च कर्तव्यम्। तदा एव शास्त्रज्ञानं वशी भवति, क्रमेण वशी भवति। तदपि एकस्मिन् समये नागच्छति, क्रमेण वशी भवति। पाणिनीयं काणादं पाणिनीयं सर्वशास्त्रोपकारकम् इति उक्तिरपि अस्ति। अतः व्याकरणप्रवेशः यदि एकवारं क्रियते अस्माभिः, व्याकरणशास्त्रप्रवेशः यदि अस्माभिः क्रियते तर्हि काव्याध्ययनं सुलभं भवति, इतिहासपुराणाध्ययनं सुलभं भवति, टीकानाम् अध्ययनं सुलभं भवति, भाष्याणाम् अध्ययनं सुलभं भवति, अन्यशास्त्र अध्ययनं सुलभं भवति। न्यायं वा वेदान्तं वा भवतु, सुलभं भवति। अतः व्याकरणशास्त्र अध्ययनस्य महान् अवसरः प्राप्तः। अयं ग्रन्थः लघुसिद्धान्तकौमुदी ग्रन्थः व्याकरणशास्त्रस्य प्राथमिकग्रन्थेषु एकः। अत्र प्रथमस्तरे प्रथम मॉड्यूल मध्ये किं किं भवति इत्यादि विषयान् सौम्या भगिनी विवृणोति। परन्तु एक एव विषयम् अहं वदामि। शास्त्राध्ययनस्य अवसरस्य लाभः अस्माभिः स्वीकरणीयः। अस्माभिः प्रतिकक्षम् अस्माकम् उपस्थितिः भवेत्। अनन्तरम् ऑडियो पश्यामः, अनन्तरं वीडियो अस्ति, अनन्तरं पश्यामः इत्यादि अश्रद्धा कदापि न भवेत्। गुरुमुखेन शास्त्रश्रवणं नाम महत् पुण्येन एव लभ्यते। एतद् विषयम् उक्त्वा अहं सौम्या भगिन्यै पुनः स्वागतं व्याहृत्य विरमामि। अहं रमा भगिनीं प्रार्थयामि सौम्या भगिन्याः विषये किंचित् वदतु इति। धन्यवादः। नमः सर्वेभ्यः। I am not as talented as the people here to speak in Sanskritam, but I just want to communicate a few aspects of Soumya here. I must say that we have an exceptional, expert in Sanskritam here, who is not only an expert, on her own, and she has achieved so much, but she is able to teach this and put this across and make an impact on
such a large number of students, and there are so many people across the world who are just waiting to learn from her. And I'm very happy that we are able to bring this together today. And what I understood from her, right, she's by over the last few years that I've been moving with her, she's extremely multifaceted and talented, and a very organized and structured teacher. So what happens is she uses most of the methodologies that we see in other traditional or I would say other modern or contemporary subjects. And that is why I think she is able to appeal to more of the younger audience, as well as the senior citizens. So if you see in today's class, we have a wide range of students, and all of us are excited and are waiting to listen to her. Now, the way she conducted the test, right, I was seeing the compassion with which she was trying to study the students, right, because she wanted to make sure that all students benefited from this course, and therefore she took the trouble of benchmarking the test repeatedly to make sure that she pitched it at the right level. And I think she has gone through a lot of, she spent a lot of effort and got it right finally, right? So that's a very nice aspect that I noted about her. And we are in fact extremely lucky. I would say it's very unique that we have a traditional Sanskrit teacher who exploits technology to the fullest extent. I'm yet to see another person like her that way, whether it's PowerPoints, whether it's the website, whether it is our course material, exercises, any of these, right? She uses all the modern techniques that other teachers uses. And I think, as Venkat sir said, we should try and use this to our advantage rather than using it as something where, we put off our studies saying, okay, the video is there or the material is there, right? It's very, very important. So I am as excited as all of you. And I'm very happy to, have got the opportunity to speak a few words about Soumya Bhagini. Soumya Bhagini, over to you, and we're just waiting for you to start.